कपर्दिनं महादेवं सर्वविद्याविशारदं सर्वज्ञं सर्वदृग्ध्येयं सर्वशक्तिसमन्वितं सर्वात्मानं जगद्व्यापिनं सर्वेशं शङ्करं शिवं सर्वदुःखहरं देवं सर्वलोकहितं प्रभुं सर्वकामप्रदं शान्तं सर्वपापविनाशनं सर्वतीर्थमयं शुद्धं सर्वदेवमयं विभुं सर्वागमप्रवक्तारं सर्वज्ञानविशारदं सर्वयोगिनमध्यस्थं सर्वध्यानपरायणं सर्ववेदान्तसारं च सर्वसाक्षिस्वरूपिणं सर्वाभरणसंयुक्तं सर्वायुधधरोहरं सर्वोपचारयुक्तं च सर्वाङ्गसुन्दरं विभुं सर्वमङ्गलदं देवं सर्वारिष्टविनाशनं सर्वसिद्धिप्रदं शम्भुं सर्वगौरीपतिं हरं सर्वानन्दमयं शान्तं सर्वलोकैकनायकं सर्वदेवाधिदेवं च सर्वेशं परमेश्वरं सर्वकारणमेकं च सर्वदुःखविनाशनं सर्वसौख्यप्रदं देवं सर्वाभीष्टफलप्रदं सर्वदैवतसंसेव्यं सर्वलोकैकपावनं सर्वसत्त्वमयं शुद्धं सर्वतेजस्विनं विभुं सर्वलोकैकवन्द्यं च सर्वलोकैकसाक्षिणं सर्वज्ञं सर्वविच्छम्भु सर्वलोकैकनायकं सर्वदेवमयं शान्तं सर्वात्मानं शिवं प्रभुम् कपर्दिनं महादेवं सर्वविद्याविशारदं सर्वज्ञं सर्वदृग्ध्येयं सर्वशक्तिसमन्वितं सर्वात्मानं जगद्व्यापिनं सर्वेशं शङ्करं शिवं सर्वदुःखहरं देवं सर्वलोकहितं प्रभुं सर्वकामप्रदं शान्तं सर्वपापविनाशनं सर्वतीर्थमयं शुद्धं सर्वदेवमयं विभुं सर्वागमप्रवक्तारं सर्वज्ञानविशारदं सर्वयोगिनमध्यस्थं सर्वध्यानपरायणं सर्ववेदान्तसारं च सर्वसाक्षिस्वरूपिणं सर्वाभरणसंयुक्तं सर्वायुधधरोहरं सर्वोपचारयुक्तं च सर्वाङ्गसुन्दरं विभुं सर्वमङ्गलदं देवं सर्वारिष्टविनाशनं सर्वसिद्धिप्रदं शम्भुं सर्वगौरीपतिं हरं सर्वानन्दमयं शान्तं सर्वलोकैकनायकं सर्वदेवाधिदेवं च सर्वेशं परमेश्वरं सर्वकारणमेकं च सर्वदुःखविनाशनं सर्वसौख्यप्रदं देवं सर्वाभीष्टफलप्रदं सर्वदैवतसंसेव्यं सर्वलोकैकपावनं सर्वसत्त्वमयं शुद्धं सर्वतेजस्विनं विभुं सर्वलोकैकवन्द्यं च सर्वलोकैकसाक्षिणं सर्वज्ञं सर्वविच्छम्भु सर्वलोकैकनायकं सर्वदेवमयं शान्तं